सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। श्रीरामपत्नी जनकस्य पुत्री सीताङ्गना सुन्दरकोमलाङ्गी भूगर्भजाता भुवनैकमाता वधूवराभ्यां वरदा भवन्तु। शिवस्य पत्नी गिरिराजपुत्री सुवर्णदिव्याम्बररत्नभूषा कल्याणगौरी शुभमङ्गलार्थी वधूवराभ्यां वरदा भवन्तु। जानक्याः कमलामलाञ्जलिपुटे याः पद्मरागायताः।